सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीहसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नमः योभवे च नमः शङ्कराय च यष्कराय च नमः शिवाय च शिवपतराय च अंड ब्रह्मांड कोटी अखिल परिपालना पूर्णा जगत्कारणा सत्य देव देव प्रिया वेद वेदार्थ